श्रीसूक्तम् ॐ श्रीमात्रे नमः। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः ताम आवह जातवेदो लक्ष्मीमपगामिनीं यस्यां हिरण्यविन्देयं गामस्वं पुरुषाननम् अश्वपूर्वां रथमज्जां हस्तिनादा प्रबोधिनीं श्रियं देवीमुपह्मये श्रीमा देवी जुषतां कांसोऽस्मितां हिरण्यप्राकारमर्तां ज्वलन्तीं तृप्तां तत्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासं यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि मायान्तरायश्चु बाह्य अलक्ष्मी उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठामलक्ष्मी नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् निन्नुत मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियं मनसः काममाकोति वाचसच्चमसीमहि पशूनां रूपमन्नश्च मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूतो मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिक्लीता वस मे गृहे निचदेवी मातरङ्गा श्रियं वासय मे कुले आद्दां यः करणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आद्दां पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः ताम आवह जातवेदो लक्ष्मीमपगामिनीं यस्यां हिरण्यं प्रभूतं गावदास स्वान्विन्देयं पुरुषाननम् यशुचिप्रयतो भूत्वा जुहुयादाज्यमन्वहम् श्रियं पञ्चुदशक्षं च श्रीकाम सततं जपेत् आनन्दकर्दमच्चैव चिक्लीता इति विश्रुता ऋषयन्ते त्रयपुत्रा स्वयं श्रीदेवी देवता पद्मासने पद्मऊरु पद्माक्षी पद्मसम्भवे त्वां मां भजस्म पद्माक्षी येन सौख्यं लभाम्यहम् अश्वदायी गोदायी धनदायी महाधने धनं मे जुषतां देवी सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यं हस्वस्वादिकवेरदम् प्रजानां भवसि माता आयुष्मन्तं करोतु मां चन्द्राभां लक्ष्मीमीशानां सूर्याभां श्रियमीश्वरीं चन्द्रसूर्याग्निवर्णाभां श्रीमहालक्ष्मीमुपास्महे धनमग्दिर्धनं वायुर्धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वरणं धनमश्नुते वैनतेयं पिब सोमं पिबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सदा वर्षान्तु तु विभावरी दिवो अभ्रश्य विद्युता रोहान्तु सर्वबीजान्य ब्रह्मद्विषोजहि पद्मप्रिये पद्मिनी पद्महस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले पद्ममयि सन्निधस्त्वः या सा पद्मासनस्था विपुलकटितटी पद्मपत्रायताक्षी गम्भीरवर्तनाभिस्तनवरनमित शुभ्रवस्तोत्तरीया लक्ष्मीर्दिव्यै गजेन्द्रै मणिकनिकचितैः स्नापितैः हेमकुम्भै नित्यं स पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्तां लक्ष्मी क्षीरसमुद्रराजतनयां श्रीरङ्गदामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियं सिद्धलक्ष्मीर्मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मी वरलक्ष्मीश्च प्रसन्ना मम सर्वदा वराङ्कुशोपासमभीति मुरारकरैर्वहन्तीं कमलासनस्तां
बालार्ककोटिप्रतिभात्रिनेत्रं भजेऽहमर्जां जगदीश्वरीं तां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तु ते। ॐ महादेवे च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ शान्तिः शान्तिः शान्तिः।